संस्कृतस्य मुख्यभाषणं श्रोतुं वयं प्रतीक्षमाणाः स्मः। संस्कृतभारत्याः कर्णाटकराज्यस्य प्रकल्पप्रमुखः श्रीमान् सत्यनारायण महाभागान् तेषां मुख्यभाषणं कुर्वन्तु इति प्रार्थये। अद्य संस्कृत दिनमस्ति।
धर्माचार्याः सन्ति। अत्र वयं पुरतः उपविष्टवन्तः सामाजिकाः स्मः, विविधेषु क्षेत्रेषु कार्यं कुर्वाणाः स्मः। भारतस्य भविष्यनिर्मातारः अत्र पुरतः सन्ति, अस्माकं पुरतः। एतत् सर्वं यदि एताभ्यां द्वाभ्यां नेत्राभ्यां भवान् पश्यति तर्हि किम् अस्माकं देशस्य किं वैशिष्ट्यमासीत्, किम् अस्माभिः स्वीकृत्य अग्रे गन्तव्यमग्रे आसीत् कश्चन कालः इति वयं वदन्तः स्मः। आम् सत्यं, संस्कृतस्य कारणतः जगति शान्तिः आसीत्। संस्कृतभाषायाः कारणतः जनानाम् अन्तरङ्गे परस्पर समन्वयः आसीत्। संस्कृतभाषा कारणतः सामाजिक सामरस्यम् आसीत्। संस्कृतभाषा कारणतः एव भाषा सामरस्यम् आसीत्, सामाजिक सामरस्यम् आसीत्, जनानां सामरस्यम् आसीत्, मत सामरस्यम् आसीत्, पन्थ सामरस्यम् आसीत् समग्रे जगति। यदा एतत् सर्वं भारतेन प्रदत्तमासीत् तदा भारतं विश्वगुरुः आसीत्। श्रुतवन्तः वयम्। इदानीं तर्हि का स्थितिः? इदानीमपि जगत् भारतं पश्यति, जगतः जनाः भारतं पश्यन्ति। किमर्थं? भारतेन यत् प्रदत्तं ज्ञानमासीत्, तत्त्वज्ञानस्य भूमिः भारतं, संस्कृतेः भूमिः भारतं, धर्मस्य विचारस्य भूमिः भारतं, विज्ञानस्य भूमिः भारतं। अद्यतन आधुनिकपरिभाषायां वक्तव्यं चेत् मैनेजमेंट भूमिः भारतं। कथं भवान् प्रतिपादयति महोदय? प्रश्नः स्यात् भवताम्। आम्, अहं प्रतिपादयितुं शक्नोमि। यतः चिन्तयन्तु, वेदः किं वदति? वेदः वदति भवता जीवनं कथं करणीयं, भवता व्यवहारः कथं करणीयः। वेदः, ऋग्वेदः वदति भवान् भवतः जीवने किं किं करणीयं, सामाजिकजीवने किं करणीयं, पारिवारिकजीवने करणीयं किं करणीयं, विद्यार्थीजीवने किं करणीयं, परस्पर अन्यदेशीयैः व्यवहारः कथं करणीयः, ऋग्वेदे उल्लेखः अस्ति। यदि दया दृष्ट्या भवान् पश्यति तर्हि वेदस्य आराधना करणीया अस्माभिः प्रतिदिनम्। एकः वेदः, चतुर्णां वेदानामपि तत्त्वं, चिन्तनं, व्यवहारः, जीवनक्रमः, तत्र उल्लिखिताः विषयाः एते एव विषयाः। एतान् विषयान् वयं परित्यक्तवन्तः, अतः अस्माकं संस्कृतिः विनष्टा। अस्माकं जीवन आदर्शस्य ये उपनिषत् विचाराः आसन् तान् परित्यक्तवन्तः वयं। भगवद्गीतायां श्रीकृष्णः अर्जुनं निमित्तीकृत्य यान् उपदेशान् उक्तवान् 18 अध्यायेषु, तेषु कति विचाराणाम् आत्मसात् कृत्वा अद्य अस्माकं परम्परायाम् अस्ति वयं विस्मृतवन्तः स्यात्। केषुचित् गृहेषु, केषुचित् परिवारेषु तस्य आचरणम् अस्ति। न निराशावादिनः वयं, परन्तु एतदपि अस्माभिः अवगन्तव्यं, यदा अस्माभिः अस्माकं जीवनस्य, अस्माकं चिन्तनस्य आधारेण अस्माकं व्यवहारः परिवारजीवने आनेतव्यं, सामाजिकजीवने आनेतव्यं, विद्यार्थीजीवने आनेतव्यं, तर्हि अस्माभिः यद्यद् अस्मत् प्राचीनैः उक्तम् आसीत्, न प्राचीनकथा, प्राचीनं न तत्, अत्यन्तम् आधुनिके युगे, ग्लोबलैजेशन् युगे अद्य भारतस्य विचारस्य आधारेण अद्य सामरस्यं भवेत् इति चिन्तनं चलति। जलसंरक्षणविषये भारतस्य वेदस्य उल्लेखस्य आधारेण करणीयमिति चिन्तनं चलति। अद्यतन सामाजिकपरिदृश्ये चिन्तयति तर्हि परिसरस्य विषये चिन्तनं चलति, पौरुषविषयेषु आधुनिकविषये चिन्तनं चलति। परन्तु एतस्य सर्वस्यानन्तरं संस्कृतभाषायां डॉक्टर APJ अब्दुल कलाम एकं स्वप्नं दृष्टवान्। न केवलं सः स्वप्नं दृष्टवान् इति न, परन्तु कश्चन जनः वदति तर्हि जनाः स्वीकुर्वन्ति 2020 भारतं सूपर् पवर् भवति इति सः कदाचित् उक्तवान् आसीत्। सः एकः महाशयः, तादृशाः बहवः उक्तवन्तः। स्वामी विवेकानन्दः अपि उक्तवान् आसीत्। स्वामी विवेकानन्दः एकं वाक्यम् उक्तवान्।
नगरे यत् भाषणं कृतवान् तत्सर्वं वयं स्मरामः। परन्तु विवेकानन्दः भाषणम् आङ्ग्लभाषायां कृतवान्, परन्तु तत्र उक्ताः विचाराः के आसन्? वेदस्य उपनिषदः आधारेण सः तत्र उल्लेखं कृतवान्। तस्मात् विवेकानन्दः विश्वविख्यातः जातः। यत्र यत्र सः इंग्लैंड गतवान्, ऐर्लैंड गतवान्, यूरोपीय देशेषु प्रवासं कृतवान्, सः यत्र यत्र गच्छति स्म तत्र वेदस्य उपनिषदः भगवद्गीतायाः संस्कृतभाषायाः उल्लेखं करोति स्म। तदर्थं विश्वविख्यातः। आचार्य चाणक्यः सः संस्कृतस्य अध्ययनं कृतवान्। संस्कृतद्वारा वेदद्वारा सामाजिकपरिवर्तनम् आनेतव्यं तत् कार्यं कृतवान्। आधुनिककालखण्डे डॉक्टर बी.आर. अम्बेडकर, लोकमान्य तिलक, गांधीजी एते ये सन्ति, एते सर्वेपि संस्कृतं तेषां जीवने प्रविष्टम् आसीत्। तदर्थं ते सामाजिकजीवने परिवर्तनम् आनेतुं शक्तवन्तः। यदि सामाजिकेषु, धार्मिकनायकेषु, शैक्षणिकनायकेषु, धर्माचार्येषु संस्कृतं कश्चन किञ्चित् परित्यज्य, संस्कृतम् इत्यस्य अर्थः अहं यया भाषया व्यवहरामि, भवान् यया भाषया व्यवहरति, बालिका यया भाषया व्यवहरति, भाषा व्यवहारमात्रेण ते कृतवन्तः इति तात्पर्यं न। अत्र यत् ज्ञानं निहितमासीत्, अस्य ज्ञानस्य आधारेण तैः एतत् कार्यं साधितमासीत् इति अस्माभिः अवगन्तव्यम्। यः कश्चन अत्रत्यं ज्ञानं परित्यज्य अन्यदेव सः चिन्तयति तर्हि सः सामाजिककार्ये सफलः न भवति। दर्शयति जनाः तस्य अनुयायिनः अद्यपर्यन्तं लक्षशः जनाः सन्ति। तादृशः कश्चन जनः अस्ति चेत् भवन्तः भारते दर्शयति, अन्यदेशेषु स्युः बहवः, परन्तु भारतस्य वैशिष्ट्यं नाम संस्कृतदिनस्यापि किञ्चित् वैशिष्ट्यमस्ति। भारतेन स्वातन्त्र्यं प्राप्तं, कदा स्वातन्त्र्यं प्राप्तं भगिनि? 1947 दशपक्षे एव आचरणं कृतं प्रारम्भं। परन्तु भारतेन स्वातन्त्र्यं प्राप्तं, स्वराज्यं प्राप्तं, परन्तु भारतीयैः अस्माभिः धर्मस्य विषये चिन्तनं न कृतं, भाषायाः विषये चिन्तनं न कृतं। किमर्थं न कृतं? 1969 मध्ये इंदिरा गांधी भारतस्य प्रधानमन्त्रिणी यदा आसीत् तदा सः एकं घोषणां कृतवती, श्रावणपूर्णिमादिनं भारते सर्वत्रापि संस्कृतदिनत्वेन आचरणीयमिति। स्वातन्त्र्यं प्राप्तं 1947 मध्ये, घोषणां जातं 1969 मध्ये। कति वर्षाणानन्तरं भवतु नाम त्यजतु। एकदिनं संस्कृतदिनत्वेन आचरणीयमिति घोषणां कृतं केन्द्रसर्वकारेण, जनाः अपि अङ्गीकृतवन्तः। एतत् उचितमस्ति वा? चिन्तयतु भवन्तः। आं साङ्केतिकरूपेण संस्कृतदिनस्य आचरणं करणीयम्। 1992 मध्ये, 1981 मध्ये संस्कृत आन्दोलनम् आरब्धम् एतस्मिन् बेङ्गलूरुनगरे एव। अद्य भारतस्य 2400 सेण्टर् मध्ये संस्कृतभारत्याः कार्याणि चलन्ति, कार्यकर्तारः सन्ति। जगतः 19 देशेषु संस्कृतभारत्याः शिबिराणि चालितानि, 10 दिन आवासीय शिबिराणि, सम्भाषणशिबिराणि, भिन्नभिन्नशिबिराणि। परन्तु 1992 मध्ये केचन भारतस्य प्रमुखाः शिक्षणतज्ञाः, सांस्कृतिकजनाः, संस्कृतविद्वांसः, कार्यकर्तारः उपविश्य एकां योजनां कृतवन्तः, यस्याः योजनायाः इम्प्लिमेण्टेशन् 8 वर्षानन्तरं करणीयम्। 2000 मध्ये भारते आवर्षं संस्कृतवर्षस्य आचरणं करणीयम् इति योजनां कृतवन्तः। तदर्थम् 8 वर्षाणां सज्जता जाता। पश्चात् 2000 संस्कृतवर्षत्वेन आचरणितं। जगतः इतिहासे इस्रेल देशे हिब्रू काचित् भाषा आसीत्, कथां जानन्ति, हिब्रू भाषायाः पुनरुज्जीवनं कथम् अभवत् इत्यादि न विस्तारयामि। परन्तु द्वितीयाः या भाषा, यां भाषां वयं देवभाषामिति चिन्तयामः,
तस्याः भाषायाः आवर्षं संस्कृतवर्षत्वेन आचरणीयम् इति घोषणं केन्द्रसर्वकारेण 1999 मध्ये करणीयम् आपतितम्। किमर्थं? जनाः इष्टवन्तः, जनानां तादृश आक्रोशः आसीत्। जनानां प्रभावेन, कार्यकर्तॄणां प्रभावेन, सामाजिकानां, धार्मिकनायकानां, शैक्षणिकनायकानां प्रभावेन 2000 वर्षं संस्कृतवर्षत्वेन आवर्षम् आचरणीयमिति केन्द्रसर्वकारेण केचन राज्यसर्वकारजनाः अपि घोषणां कृतवन्तः। स्मरन्तु, तदनन्तरवर्षे 2001 मध्ये सर्वकारेण एकसप्ताहं यावत् निरन्तरं भारते प्रतिवर्षं संस्कृतसप्ताहस्य आचरणं भवेत् इत्यपि विचारः स्वीकृतः। अद्य भारते प्रतिवर्षं सहस्राधिकस्थानेषु संस्कृतसप्ताह कार्यक्रमः गत 8 वर्षेभ्यः 10 वर्षेभ्यः चलति। किमर्थं? जनेषु जागृतिः भवेत्, जनाः संस्कृतं स्वीकुर्युः, अस्माकं विस्मृतिः या अस्ति तस्याः स्मरणं भवेत्। तदर्थं संस्कृतसप्ताहस्य, संस्कृतदिनस्य आचरणम् एतत् साङ्केतिकमात्रमस्ति। अस्माभिः चिन्तनं करणीयं विषयद्वये। एकः विषयः, यदि मम परिवारे, मम व्यक्तिगतजीवने संस्कृतं प्रविशति तर्हि कः लाभः भवति, किं परिवर्तनं मम जीवने आगच्छति, मम परिवारे आगच्छति, मम समाजजीवने आगच्छति, एतस्य विषये किञ्चित् चिन्तनं करणीयम्। अत्र बालाः अपि सन्ति, बालाः अपि संस्कृतेन व्यवहारं कुर्वन्ति, संस्कृतेन वार्तालापं कुर्वन्ति। संस्कृतवार्तालापस्य उद्देशः कः? संस्कृतेन व्यवहारं करोति चेत् किं मार्क्स् मिलति, विद्यालये संस्कृतं पठति चेत् निश्चयेन उत्तम अङ्काः प्राप्नुवन्ति। सत्यमेव। तावन्मात्रं वा न, आचार्यस्य चाणक्यस्य एकं वचनं भवन्तः शृण्वन्तु, स्मरन्तु सर्वदा छात्राः। सः चन्द्रगुप्तः इति लघुबालः आसीत्। तं बालं सः स्वस्य गृहात् यदा नयते तदा माता वदति, न मानयतु मानयतु, मम लघुबालः अस्ति, मम पुत्रः अस्ति, किमर्थं नयते एतं, भवान् तु नष्टः अस्ति चाणक्यः, किमर्थम् एतं नयते? चन्द्रगुप्तं लघुबालः तदा वदति, यदि भवती प्रेषयितुम् इच्छति तर्हि प्रेषयतु, चन्द्रगुप्त भवान् यदि इच्छति तर्हि आगच्छतु, एतावदेव उक्त्वा सः निर्गच्छति तस्मात् गृहात्। तस्य गृहे चन्द्रगुप्तस्य मातुः वार्तालापः चलति। तदा सः वदति, माता, आचार्यः चाणक्यः उक्तवान् अस्ति, भवान् मया सह आगच्छेत्, अन्यत् सर्वचिन्तां भवान् परित्यजतु, भवतः सर्वस्य योगक्षेम स्वीकर्ता अहम्। आचार्य इदानीं मातुः वाक्यं श्रोतव्यम् अथवा आचार्यस्य चाणक्यस्य वाक्यं श्रोतव्यं? चन्द्रगुप्तेन द्वन्द्वं। तदा माता अपि वदति, पश्यतु, आचार्यः चाणक्यः यत् वदति तत् सत्यमेव भवति, सः अन्यथा न वदति, सः बहु विचिन्त्य वदति, यतः सः तत्त्वज्ञानी अस्ति इति माता उक्त्वा, भवान् यथेच्छति तथा कुरु, परन्तु आचार्यस्य चाणक्यस्य मार्गदर्शने भवान् अग्रे अनुसरतु। मातुः वाक्यमेतत्। आचार्यः चाणक्यः एकं सामान्यं बालकं स्वीकृत्य कार्यं न कृतवान्। सः पाटलिपुत्रे तक्षशिलायां भारतस्य यत्र यत्र सः गच्छति स्म तत्र सर्वत्रापि छात्रान् उद्दिश्य वदति स्म, यदि अस्मिन् कालखण्डे, इत्युक्ते चाणक्यस्य कालखण्डस्य उदाहरणं वदति सः, यदि अस्मिन् कालखण्डे भवद्भिः परिवर्तनम् आनेतव्यं तर्हि भवान् उत्तमः छात्रः भवेत्। यद्यद् भवान् छात्रदशायां ज्ञातुमिच्छति तद् ज्ञानात् पश्चात् समाजाय यद् ज्ञातवान् अस्ति तत् पश्चात् दातव्यं भवतः। एतत् चाणक्यस्य चिन्तनमासीत्। एवमेव अस्मत् लघुछात्राः बालाः अपि भारतस्य भविष्यनिर्मातारः। अतः ज्येष्ठाः वयं ये अत्र उपस्थिताः स्मः, अस्माकम् उत्तरदायित्वम् अस्माकम् अग्रिमपरम्परायां नेक्स्ट् जनरेशन् कृते अस्माभिः यत् दातव्यं तद्विषये चिन्तनं करणीयं। यदि भारतं 2000
मातृभाषाया अस्ति। अत्र तेलुगु अस्ति, तमिळ्, कन्नड, मलयाळं, हिन्दी इत्यादि भाषिणः वयम् अत्र स्मः, सर्वभाषिणः अत्र स्मः। परन्तु अस्माकं सर्वेषामपि समाना एका भाषा अस्ति, संस्कृतं। समाना एका संस्कृतिः अस्ति। तर्हि सा हिन्दुसंस्कृतिः, यस्य संस्कृतेः प्रभावेन विश्वविख्यातः आसीत् स्वामी विवेकानन्दः, तस्य 150 इदानीम् आचरणं प्रचलति जगति सर्वत्रापि। सः एव स्वामी विवेकानन्दः एकस्मिन् हस्ते संस्कृतं गृहीत्वा गतवान्। तस्य यदा जामिता भवति स्म, अथवा तस्य यदा किञ्चिदिव व्यक्तिजीवने सहजतया सर्वेषामपि भवति, दुःखं भवति, खेदः भवति, जामिता भवति, एतत् न भवति इति नास्ति। श्रीरामस्यापि आसीत्, श्रीकृष्णस्यापि आसीत्, वयं श्रुतवन्तः। यदा यदा भवति स्म सः तदा सिद्धान्तकौमुदीं स्वीकृत्य किञ्चित् पठति स्म। सिद्धान्तकौमुदी तस्य स्यूते भवति स्म। एवमेव अस्माभिरपि अग्रिम 8 वर्षाणां 10 वर्षाणाम् अनन्तरं भारतस्य चित्रम् एतादृशं द्रष्टव्यम्। एताभ्यामेव द्वाभ्यां नेत्राभ्याम् अस्माभिः द्रष्टव्यम्। भारतस्य एकं सुन्दरं दृश्यं भारतमाता तदेव चिन्तयति। यदि तद् दृश्यम् अस्माभिः द्रष्टव्यं, जनानां मुखे संस्कृतं विलसेत्, अस्माकं कर्णाभ्यां संस्कृतमेव श्रोतव्यं सर्वत्रापि। वयं यदा अमेरिकां गच्छामः, जर्मनी गच्छामः, हार्वर्ड् विश्वविद्यालयं गच्छति तर्हि संस्कृतं श्रूयते। लण्डन् मध्ये एकं विद्यालयं गच्छति, तत्र संस्कृतं श्रूयते। तदेव भारतस्य वाराणसी गच्छति अथवा भारतस्य काश्मीरं गच्छति, तत्र संस्कृतमस्ति। जम्मू काश्मीर राज्ये भारतस्य शारदायाः मूलस्थानं, यस्मिन् शारदायाः मूलस्थाने एकः विद्यालयः अस्ति, एकमात्र विद्यालयः अस्ति। केन्द्रसर्वकारस्य मानितविश्वविद्यालयस्य एकः विद्यालयः जम्मू काश्मीर राज्ये अस्ति। चिन्तयन्तु, भारतस्य प्रति गृहं संस्कृतगृहम् आसीत्। कन्याकुमारीतः काश्मीरपर्यन्तम्, अस्सांतः अफगानिस्तान् पर्यन्तं गृहं संस्कृतगृहम् आसीत्। जनानां व्यवहारभाषा संस्कृतम् आसीत्, जनानां चिन्तनभाषा संस्कृतम् आसीत्। जनजीवनस्य सर्वेषु अपि क्षेत्रेषु संस्कृतं प्रविष्टम् आसीत्। धार्मिकक्षेत्रे संस्कृतम् आसीत्। धर्माचार्याणां परस्परं चर्चा संस्कृतेन भवति स्म, विदुषां चर्चा संस्कृतेन भवति स्म। राजनैतिकजनानां परस्परं व्यवहारचिन्तनं, राज्ञः सामान्यजनैः सह चिन्तनं संस्कृतेन भवति स्म। सांस्कृतिकचिन्तनं संस्कृतेन आसीत्। नृत्य, कला इत्यादिषु संस्कृतमासीत्। वाणिज्यक्षेत्रे संस्कृतमासीत्। कदा? केवलं 1000 वर्षात् पूर्वं। न बहु प्राचीनकथा एषा, ऋग्वेदस्य कथा न, यजुर्वेदस्य कृतयुगस्य कालस्य कथा न, कलियुगस्य एव। गत 1000 वर्षात् पूर्वं भारतभूम्याम् एतत् सर्वम् आसीत्। तर्हि पुनरपि अस्माभिः तादृशमेकं दृश्यं द्रष्टव्यम्। तादृशमेकं वातावरणं समग्रे जगति द्रष्टव्यम्। यदि समग्रे जगति वयं द्रष्टुमिच्छामः, तर्हि मम गृहे प्रथमं संस्कृतं भवेत्। मम गृहस्य भाषा, मम मातृभाषा तेलुगु, तमिळु, हिन्दी, मलयाळं यत्किमपि भवतु, तया भाषया सह संस्कृतमेव प्रविशेत्। मम अग्रिम जनरेशन् मध्ये मम पुत्रः, पौत्रः, प्रपौत्रः संस्कृतवाणीं शृणुयात् गृहे गृहे। तादृशम् एकं वातावरणम् अस्माभिः अनेतव्यं। तदर्थं संस्कृतभारती उद्युक्ता अस्ति। अद्य सर्वत्रापि एतादृशमेकं वातावरणं दृश्यते। भवताम् अनुभवः स्यात्, IT तन्त्रज्ञाः सन्ति, बहवः गृहिण्यः अत्र सन्ति। भवतां परस्परं यत्र यत्र गच्छति तत्र भवन्तः ज्ञातुं शक्नुवन्ति, श्रोतुं शक्नुवन्ति। अतः एव पाठयेम संस्कृतं जगति सर्वमानवान् इति एकं गीतम् इदानीं कश्चन उक्तवान्। पाठयेम संस्कृतं जगति सर्वमानवान्। यदि जगति सर्वमानवान् वयं संस्कृतं पाठयितुम् इच्छामः, तर्हि अस्माभिः तद् वाक्यम् अग्रिम 7-8 वर्षाणि यावत् वेदमन्त्ररूपेण
रचितः भवेत् तदर्थम् अस्माभिः चिन्तनं करणीयम्। अतः भवतां गृहं संस्कृतं भवेत्, गृहं भवेत्, अस्माकं जीवनभाषा संस्कृतं भवेत्, जीवन आदर्शः जीवनमौल्यानि संस्कृतेन एव निरन्तरं प्रवाहरूपेण अस्माकं जीवने आगच्छेत्। एतावदेव मम निवेदनमस्ति। संस्कृतभारतेति एतन्मनसि निधाय एव कार्यं करोति। एतावदेव उक्त्वा विरमामि।